श्री गणेशाय नमः। श्री शालिग्राम स्तोत्रम् विनियोगः। अस्य श्री शालिग्राम स्तोत्र मंत्रस्य श्री भगवान् ऋषिः नारायणो देवता अनुष्टुप् छन्दः। श्री शालिग्राम स्तोत्र मंत्र जपे विनियोगः। युधिष्ठिर्वाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा। शालग्रामो भवेद्देवो देवी द्वारावती भवेत्। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। शालग्रामशिला यत्र यत्र द्वारावती शिला। उभयो संगमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृत पापानां प्रायश्चित्तं य इच्छति। शालग्रामशिलावारी पापहारी नमोस्तुते। अकाल मृत्युहरणं सर्वव्याधिविनाशनं। विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि। अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं। प्रक्षालशुद्धं तत्तोयं ब्रह्महत्यां व्यपूहति। अग्न्यष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णो योष्णाति नित्यं पुरतो मुरारेः। प्राप्नोति यज्ञायुधकोटिपुण्यम्। खण्डिताः सम्पुटिता भिन्ना वनिदग्धास्तथैव च। शालग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना। न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवम्। शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितं। तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा। तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रेण दृश्यते। सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते। श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं। गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितं। शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदिश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं
मध्ये चक्रां प्रतिष्ठितां पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिविटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरिव च लग्नचक्रे भवेद्याधिर्विदारी मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टां भक्षितव्यां तुलसीदलमिश्रितां कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामे शिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा शालग्रामे शिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेश्वरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकूटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्मादघनाशनं तस्माद्दृष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र यत्र द्वारावती शिला उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारी पापहारी नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालशुद्धं तत्तोयं ब्रह्महत्यां व्यपूहति अग्न्यष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णो योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुधकोटिपुण्यं खण्डिताः सम्पुटिता भिन्ना वनिदग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना।
न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्यसम्भवं शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रेण दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितां शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितां पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिविटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरिव च लग्नचक्रे भवेद्याधिर्विदारी मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितां कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामे शिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा शालग्रामे शिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकूटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्मादघनाशनं तस्माद्दृष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र
यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति शालग्रामशिलावारी पापहारी नमोऽस्तुते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालशुद्धं तत्तोयं ब्रह्महत्यां व्यपूहति अग्नि अष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णो योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुधकोटिपुण्यम् खण्डिताः सम्पुटिता भिन्ना वनिदग्धास्तथैव च शालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रेण दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितां शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितां पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिविटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरिव च लग्नचक्रे भवेद्याधिर्विदारी मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितां कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा शालग्रामे शिलाबिन्दुर्
हत्याकोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा शालग्रामशिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्य दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकूटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्मादघनाशनं तस्मात् दृष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे दशयोजनविस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र यत्र द्वारावती शिला उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारी पापहारी नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितां केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालशुद्धं तत्तोयं ब्रह्महत्यां व्यपूहति अग्न्यष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णो योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुधकोटिपुण्यम् खण्डिताः सम्पुटिता भिन्ना वनिदग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रेण दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा
पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितां शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितां पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिविटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरिव च लग्नचक्रे भवेद्याधिर्विदारी मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टां भक्षितव्यां तुलसीदलमिश्रितां कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामे शिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा शालग्रामे शिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकूटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्मादघनाशनं तस्माद्दृष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र द्वारावती शिला उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारी पापहारी नमोऽस्तु ते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालशुद्धं तत्तोयं ब्रह्महत्यां व्यपूहति अग्न्यष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णो
योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुधकोटिपुण्यम् खण्डिताः सम्पुटिता भिन्ना वनिदग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्यसम्भवं शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रेण दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितां शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितां पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिविटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मीनृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरिव च लग्नचक्रे भवेद्याधिर्विदारी मरणं ध्रुवं पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामे शिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा शालग्रामे शिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्सु दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकूटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्मादघनाशनं तस्माद्दृष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीदेवदेव देवेश देवतार्चनमुत्तमं तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा श्रीभगवानुवाच
गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्दीवो देवी द्वारावती भवेत् उभयो संगमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र यत्र द्वारावती शिला उभयो संगमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारी पापहारी नमोऽस्तुते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालशुद्धं तत्तोयं ब्रह्महत्यां व्यपूहति अग्न्यष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णो योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुधकोटिपुण्यम् खण्डिताः सम्पुटिता भिन्ना वनिदग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रेण दृश्यते सौभाग्यं सन्ततिं धत्ते सर्वसौख्यं ददाति च वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते वाराहरूपिणं देवं कूर्माङ्गैरविचिह्नितं गोपदं तत्र दृश्येत वाराहं वामनं तथा पीतवर्णं तु देवानां रक्तवर्णं भयावहं नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितां शङ्खचक्रगदाकूर्माः शङ्खो यत्र प्रदिश्यते शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितां पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः चिविटे च महादुःखं शूलाग्रे तु रणं ध्रुवं ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरिव च
लग्नचक्रे भवेद्याधिर्विदारी मरणं ध्रुवम् पादोदकं च निर्माल्यं मस्तके धारयेत् सदा विष्णोर्दृष्टां भक्षितव्यां तुलसीदलमिश्रितां कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा सालग्रामे शिलाबिन्दुर्हत्या कोटिविनाशनः तस्मात् सम्पूजयेद्ध्यात्वा पूजितां चापि सर्वदा शालग्रामे शिलास्तोत्रं यः पठेत् च द्विजोत्तमः स गच्छेत् परमं स्थानं यत्र लोकेशलो हरिः सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति दशावतारो देवानां पृथक् वर्णस्य दृश्यते ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात् कोट्यो हि ब्रह्महत्यानां गम्यागम्यकूटयः ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात् विष्णोः पादोदकं पीत्वा कोटिजन्मादघनाशनम् तस्माद्दृष्टगुणं पापं भूमौ बिन्दुनिपातनात् श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तमा श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजनविस्तीर्णा महाक्षेत्रवसुन्धरा सालग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः सालग्रामशिला यत्र द्वारावती शिला उभयो सङ्गमो यत्र मुक्तिस्तत्र न संशयः आजन्मकृत पापानां प्रायश्चित्तं य इच्छति सालग्रामशिलावारी पापहारी नमोऽस्तुते अकालमृत्युहरणं सर्वव्याधिविनाशनं विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहं शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत् स्नानोदकं पिबेत् नित्यं चक्राङ्कितशिलोद्भवं प्रक्षालशुद्धं तत्तोयं ब्रह्महत्यां व्यपूहति अग्न्यष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णुर्नैवेद्यभक्षणात् नैवेद्ययुक्तां तुलसी च मिश्रितां विशेषतः पादजलेन विष्णो योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुधकोटिपुण्यम् खण्डिताः सम्पुटिता भिन्ना वनिदग्धास्तथैव च सालग्रामशिला यत्र तत्र दोषो न विद्यते न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालग्रामशिलार्चने ब्रह्महत्यादिकं पापं मनोवाक्ययसम्भवं शीघ्रं नश्यन्ति तत्सर्वं शालग्रामशिलार्चनात् नानावर्णमयं चैव नानाभोगेन वेष्टितं तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहं कृष्णे शिलातले यत्र सूक्ष्मं चक्रेण दृश्यते सौभाग्यं सन्ततिं धत्ते
सर्वसौख्यं ददाति च। वासुदेवस्य चिह्नानि दृष्ट्वा पापै प्रमुच्यते। श्रीधरः सुकरे वामे हरिर्वर्णस्तु दृश्यते। वाराहरूपिणं देवं कूर्माङ्गैरपि चिह्नितं। गोपदं तत्र दृश्येत वाराहं वामनं तथा। पीतवर्णं तु देवानां रक्तवर्णं भयावहं। नारसिंहो भवेद्देवो मोक्षदं च प्रकीर्तितां। शङ्खचक्रगदा कूर्माः शङ्खो यत्र प्रदिश्यते। शङ्खवर्णस्य देवानां वामे देवस्य लक्षणं। दामोदरं तथा स्थूलं मध्ये चक्रं प्रतिष्ठितां। पूर्णद्वारेण संकीर्णा पीतरेखा च दृश्यते। छत्राकारे भवेद्राज्यं वर्तुले च महाश्रियः। चिविटे च महादुःखं शूलाग्रे तु रणं ध्रुवं। ललाटे शेषभोगस्तु शिरोपरि सुकाञ्चनं। चक्रकाञ्चनवर्णानां वामदेवस्य लक्षणं। वामपार्श्वे च वै चक्रे कृष्णवर्णस्तु पिङ्गलं। लक्ष्मी नृसिंहदेवानां पृथक् वर्णस्सु दृश्यते। लम्बोष्ठे च दरिद्रं स्यात् पिङ्गले हानिरिव च। लग्नचक्रे भवेद्याधिर्विदारी मरणं ध्रुवं। पादोदकं च निर्माल्यं मस्तके धारयेत् सदा। विष्णोर्दृष्टं भक्षितव्यं तुलसीदलमिश्रितं। कल्पकोटिसहस्राणि वैकुण्ठे वसते सदा। सालग्रामे शिलाबिन्दुर्हत्या कोटिविनाशनः। तस्मात् सम्पूजयेत् ध्यात्वा पूजितां चापि सर्वदा। शालग्रामे शिलास्तोत्रं यः पठेत् च द्विजोत्तमः। स गच्छेत् परमं स्थानं यत्र लोकेशरो हरिः। सर्वपापविनिर्मुक्तो विष्णुलोकं स गच्छति। दशावतारो देवानां पृथक् वर्णस्सु दृश्यते। ईप्सितं लभते राज्यं विष्णुपूजामनुक्रमात्। कोट्यो हि ब्रह्महत्यानां गम्यागम्यकूटयः। ताः सर्वा नाशमायान्ति विष्णुनैवेद्यभक्षणात्। विष्णोः पादोदकं पीत्वा कोटिजन्मादघनाशनं। तस्माद्दृष्टगुणं पापं भूमौ बिन्दुनिपातनात्।